कुशेलनमा भवधसधेत्यधा कदशशाके पने मिरे त्वि च त्वधे कराघेण तनाधिनिस्पृहा दिनानि समानशीलाभि तधीयपल्लभ तथैवनो सिद्धजयो समेयुषे कथाशिधुषे पाथवृद्धिलब्धये रमापति किं न सखादिष व्यज इति रिथोऽयं प्रियया शुधात्तया जोोप समानोपिय तनेव भावकः तथात्वधा लोघन कौदुका अध्यायौ वहल्पादन्दे पृथुकानुभयनु कथो यमाश्रयमये भवत्पुरे कृषेशु शैभ्या भवनं समेदिवा प्राविश्य वैगुल्ध्यनिवाभनिर्वृदिवो सभादिभावनया तु किं पुनः प्रभूजितं तं, तं प्रियया सपि जितं करे तध य पुराकृतो यद्युन्धनातो गुरुधारशोभिग अपतु वशं तदमश्रीमन प्रभाजुषोऽस्मात् पृथुकं पलाद बृह्यमुष्टो शकुदासिधे त्वया क्रुधं क्रुधं नन्वि अधदिसम्भ्रमाद्रमा किलो भेद्यकरं रुणो भक्तेषु भक्तेन समानिदस्त्वय पुरीं वसंलेघनिशा मघासुखो पाधा भरे ध्योत्र त्रवणो विना अययो विजय करू बस्तव कल्वनोग्रह यदि हयया शिष्य मदस्यत शुधा अभिभया के विधि ब्रज माग्नधी पुनः प्रमादवश्य मणिः प्रमालय किं मार्गविभ्रंश इति भ्रमंशणम् गृहं प्रविष्ट सधदर्शवल्लभा सखि भरिधा भूभाकरुणाकुध सरत्नशालासु वसन्नभि स्वयं समुन्नमद्भक्तिफरोमृधौ ययो त्वमेव माभूरिथ भक्तवाञ्जिथो मरुपुराधीश ധ നാരായണ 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 ായണ നാരായണ നാരായ